अभिवादय अयमहमस्मि तेजप्रकाशः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। संसदः ऐषमः प्राविड् सत्रस्य तृतीयस्य सप्ताहः। लोकसभा राज्यसभयोः विशिष्टा कार्यसूची निबद्धा, यत्र महत्त्वाधायि विधेयकानाम् अभ्युपगमनम् अथ अनेकेषु विशिष्टविधेयकेषु अपि चर्चा सूचीबद्धा अस्ति। बिहार गुजरात मध्य प्रदेशेषु आसन्दत्रये संजातस्य उपनिर्वाचनपरस्य मतदानस्य अद्य सम्मुखं स्यात् परिणामः। मतगणना प्रातः 8 वादनात् आरभेत। सुरक्षाव्यवस्थायै विहितमस्ति कठोरप्रबन्धनम्। मासेषु विशिष्टस्य श्रावणमासस्य प्रथमः अस्ति अद्य सोमवासरः। शिवालयेषु दृश्यमानम् अस्ति श्रद्धालुसम्मर्दः। हर हर महादेव इत्युद्घोषैः गुञ्जायमानमस्ति भक्तिमयं वातावरणम्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यस्य वक्तव्यमागतं सम्मुखम्। ईरान देशेन सह अद्य पुनः भवेत् वार्ता। पणव्यवहाराय नास्ति समयसीमा निर्धारणम्। अन्तिमसमये आक्रमणस्य योजनायाः स्थगनात् परमागतमस्ति एतत् तदीयं वक्तव्यम्। ग्लासगो इत्यत्र सम्पन्नं राष्ट्रमण्डलक्रीडानां भव्यं समापनम्। 30-उत्तर-द्विसहस्राब्दस्य शताब्दिकसंस्करणस्य आयोजनाय अहमदाबादनगरेण गृहीतम् आतिथ्यनेतृत्वदायित्वं। 13 स्वर्णपदकानि समेत्य 39 पदकानि विजित्य भारतं स्थितं चतुर्थे स्थाने। अथ वार्ताः सविस्तरम्। संसदः ऐषमः प्राविड् सत्रस्य तृतीयस्य सप्ताहस्य आरम्भः अद्य प्रभृतिरस्ति। एतस्मिन् सप्ताहावधौ संसदः द्वयोः अपि सदनयोः लोकसभा राज्यसभयोः विशिष्टा कार्यसूची निबद्धा वर्तते, यत्र महत्त्वाधायि विधेयकानाम् अभ्युपगमनम् अथ अनेकेषु विशिष्टविधेयकेषु चर्चा सूचीबद्धा वर्तते। तावल्लोकसभायाम् ऐषमः भारतीय सांख्यिकी संस्थान विधेयकं सांख्यिकी कार्यक्रम कार्यान्वयन मंत्री राव इंद्रजीत सिंह प्रस्तूयात्। एतेन विधेयकेन भारतीय सांख्यिकी संस्थानेभ्यः व्यापक विधितन्त्रं सन्नद्धं क्रियेत। अथ ऐषमः बैंककार बहि साक्ष्य इति विधेयकं वित्तमन्त्री पदासीना निर्मला सीतारमणवर्या प्रस्तुतं कुर्यात्। एतस्मिन् क्रमे लोकसभायाम् उच्चतम न्यायालय न्यायाधीश संख्या संशोधन विधेयकम् अपि चर्चायै सूचीबद्धम् अस्ति। अथ राज्यसभायाः कार्यसूचौ एकं विधेयकं विचारणाय अथ अभ्युपगमनाय सूचीबद्धमस्ति। ऐषमः सूक्ष्म लघु मध्यमोद्यम विकास संशोधन विधेयके उच्चसदने चर्चा भवेत्। एतद्विधेयकं षडुत्तर-द्विसहस्राब्दिके अधिनियमे संशोधनाय प्रस्तावं प्रस्तौति। प्रधानमंत्री नरेंद्र मोदी व्यसन मुक्त युवा विकसित भारत संकल्पाभियानस्य अंतर्गतं देशस्य युवजनैः साकम् आभासीयमाध्यमेन वार्तां साधितवान्। अस्य देशव्यापिनः अभियानस्य उद्देश्यं विकसित भारतस्य लक्ष्यप्राप्तौ युवजनानां संयोजनमस्ति। एतन्मध्ये प्रधानमंत्री अवदत् यत् मादकद्रव्याणि युवकानां स्वप्नं ध्वंसयन्ति भग्नयन्ति च। आज के युवा स्टार्टअप्स की दुनिया में छाए हैं, एआई को लीड कर रहे हैं, स्पोर्ट्स में तिरंगा लहरा रहे हैं, स्पेस से लेकर साइंस तक नए कीर्तिमान बना रहे हैं। लेकिन साथियों, जब कोई युवा अगर ड्रग्स के एडिक्शन में फंस जाए तो केवल एक युवा नहीं हारता, एक सपना हार जाता है, एक सपने का बाल मृत्यु हो जाती है, एक परिवार हार जाता है, पूरा का पूरा परिवार टूट जाता है। और जब परिवार में समाज में ऐसा होता है और कहीं ना कहीं राष्ट्र की शक्ति भी कमजोर पड़ जाती है। और इसलिए दुश्मन देश भी षड्यंत्र करके हमारे देश के युवाओं को
इस नशे की लत में खींचने के लिए कोई कोशिश बाकी नहीं रखते हैं। ड्रग्स सप्लाई कर करके कमाई करना और हमारे जैसे देश को तबाह करना, यह भी उनकी आतंकी साजिश का हिस्सा होता है। और इसलिए हमें हर एक युवा को नशे के चुंगल में फंसने से बचाना है। अत्रावसरे कार्यक्रमावधौ प्रधानमंत्री मादकद्रव्याणां संकटेषु तस्य च संकल्पेषु अथ उपायेषु अपि चर्चां विहितवान्। एतस्मिन्नेव क्रमे प्रधानमंत्री प्रोक्तवान् यत् प्रशासनमपि मादकद्रव्यगतस्य संघटनस्य शमनार्थं कर्तव्यत्वेन सह अथ कठोरतया समं कार्यं निष्पादयति। ड्रग्स के खिलाफ अभियान में आज सरकार भी मजबूती से युवाओं के साथ खड़ी है। देश में नशे के कारोबारियों और तस्करों पर सख्ती के साथ कार्रवाई हो रही है। पहले की तुलना में कई गुना ज्यादा गिरफ्तारियां हुई है। हजारों करोड़ रुपए की ड्रग्स भी जब्त की गई है। ये दिखाता है कि ड्रग्स के खिलाफ हमारी सरकार कितनी सख्त है। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति अगस्ट मासस्य 5 दिनाङ्कं यावत् ओडिशा राज्यस्य यात्रायां स्यात्। यात्रायाः प्रथमे दिवसे अर्थात् अद्य राष्ट्रपतिवर्या कटकस्थले जगद्गुरु कृपालु विश्वविद्यालयस्य उद्घाटनं कुर्यात्। एतत् पश्चात् श्वः राष्ट्रपतिवर्या भुवनेश्वरनगरात् ब्रह्मपुरं यावत् रेलयानेन यात्रां कुर्यात्। अत्रावधौ असौ मातुः कन्धुनी देव्याः मन्दिरे अथ तप्तपानी स्थितस्य शिवमन्दिरे दर्शनम् अथ पूजार्चनां कुर्यात्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः मादकद्रव्य विरोधे शतसप्ताहात्मकाय राष्ट्रव्यापी जनसहभागितायुताय अभियानाय सततं समर्थनं लभते। भारतीय जनता पार्टी इत्येतद्दलस्य महासचिवः तरुण चुघ इत्यसौ प्रधानमन्त्रिणः एतस्य एव अभियानस्य स्वागतं कुर्वन् कथितवान् यत् एतत् केवलम् एकम् अभियानं नास्ति, प्रत्युत देशस्य कोटिशः जनानां कृते प्रबलसन्देशः अपि अस्ति। केन्द्रीय मंत्री पीयूष गोयलः प्रधानमन्त्रिणः नरेन्द्रमोदिनः लोकप्रियताम् अथ युवकानां समर्थनं निध्याय सन्देशं प्रख्यापितवान्। तावत् पीयूष गोयलः अभिव्यक्तवान् यत् देशस्य नवसन्ततिः अर्थात् जनरेशन जेड इति पूर्णतया प्रधानमन्त्रिणा मोदिना समं स्थिरा अस्ति। यूनां समर्थनं विना प्रधानमन्त्री मोदी वारत्रयं प्रधानमन्त्री भवितुं नैव सम्भवति। एतेन साकमेव पीयूष गोयलः अवदत् यत् प्रधानमन्त्री मोदी देशस्य सर्वाधिकः लोकप्रियः नेता अस्ति। जेनजी हमेशा हमारे साथ था। आखिर प्रधानमंत्री 3 बार जीते तो बिना जेनजी के सपोर्ट के, बिना युवा शक्ति के सपोर्ट के नहीं जीत सकते थे। प्रधानमंत्री जी आज विश्व के सबसे लोकप्रिय नेता है। प्रधानमंत्री जी की फॉलोइंग, चाहे वो ट्विटर हो, फेसबुक हो, यूट्यूब हो, इंस्टाग्राम हो, शायद विश्व में सबसे ज्यादा है। उज्बेकिस्तान देशस्य विदेशमन्त्री सईदोव बख्तियार ओडिलोवेज इत्यसौ भारतस्य यात्रायाम् अस्ति। असौ अगस्त मासस्य 5 दिनाङ्कं यावदेव भारतस्य यात्रायां स्यात्। अत्रान्तरे असौ राष्ट्रपतिभवने राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया सममपि मन्त्रणामद्य कुर्यात्। तदनु असौ स्वीयेन समकक्षेण विदेशमन्त्रिणा डॉ एस जयशङ्करेण साकमपि मेलनं कुर्यात्। एतेन साकमेव असौ देहल्यां समायोक्ष्यमाणे भारत उज्बेकिस्तान बिजनेस फर्म इत्याख्ये व्यापारिकमञ्चे भागं स्वीकुर्यात्। बिजनेस फर्म इत्याख्ये सम्मेलने वाणिज्यमन्त्री पीयूष गोयलः अपि सम्मिलितः भवेत्। बिहार राज्यस्य बांकीपुर, गुजरात राज्यस्य मंजलपुरस्य अथ मध्यप्रदेशस्य दतिया क्षेत्रस्य विधानसभा क्षेत्रेषु सञ्जातानाम् उपनिर्वाचनानां परिणामः अद्य घोषितः स्यात्। एतेभ्यः 3 आसनेभ्यः मतगणनायाः सर्वाः सज्जताः पूर्णतां गताः सन्ति। मतगणना अद्य प्रातः 8 वादने प्रैष्य मतपत्राणां गणनया साकं समारभेत। अपरतः प्रातः 8:30 वादने वैद्युतिकीय मतपत्राणां गणना स्यात्। अवधातव्यमस्ति यत् एतेषु 3 विधानसभा आसनेषु मतदानं जुलाई मासस्य 30 दिनाङ्के सम्पन्नमासीत्।
निर्वाचनायोगेन तावत् निष्पक्ष सुचारु मतगणनार्थं सर्वेषु मतगणनाकेन्द्रेषु सुरक्षायाः कठोरप्रबन्धनानि विहितानि सन्ति। स्यूटा क्षेत्रे प्रवासिजनसङ्कटस्य सन्दर्भे स्पेन् देशेन रविवासरे उत्तराफ्रीकावर्तेषु स्यूटा क्षेत्रस्य सामुद्रिकसीमासु फ्लोटिंग समुद्री बैरियर अर्थात सामुद्रिक प्लवावरोधकं प्रयुक्तमस्ति, यद्धि सीमा नियन्त्रणम् अतोपि कठोरं विधातुमस्ति। सद्य एव सहस्रशः प्रवासिनः, येषु अनेके जनाः तीर्थः आगताः आसन्, एतस्मिन् च क्षेत्रे सम्प्राप्ताः आसन्। स्पेन् देशस्य अधिकारिभिः रविवासरे उक्तं यदि तत्सङ्कटसम्बद्धानाम् आधिकारिकतया मृतकानां संख्या संवर्ध्य 270 अभवत्। अथापि स्यूटा इत्येतस्य क्षेत्रीयप्रशासनस्य कथनमस्ति यत् नगरस्य मृतशवगृहेषु 88 शवानि सन्ति। तेषां परिज्ञानप्रक्रिया अधुनापि प्रवर्तिता अस्ति। अथापि बृहत्स्तरे प्रवासिनाम् आगमनं प्रायः अधुना क्षीणतां गतमस्ति, किन्तु स्थितिः पूर्णतः सामान्या न अभवत्। रविवासरे अपि तत्र आरक्षिसैन्यकर्मिणां समस्तनगरे सुरक्षाभियानं प्रवर्तमानम् आसीत्। ईरान संयुक्तराज्य अमेरिका देशयोर्मध्ये विवर्धमानस्य संघर्षस्य मध्ये एकवारं पुनः कूटनीतिकप्रयासाः तीव्रीभूताः दृश्यन्ते। तत्र राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यमुना संकेतः प्रदत्तः यद् ईरान देशेन सह अद्य विशिष्टः वार्ताक्रमः सम्पद्येत। अथापि संभावितसन्धये समयसीमा नियता नास्ति कस्मै अपि। तेन प्रतिषिद्धं। तस्य वक्तव्यमस्ति यत् तदीय प्राथमिकता सैन्यसङ्घर्षः नास्ति, अपि तु वार्ताभिः समाधानमस्ति, येन स्ट्रेट ऑफ हॉर्मुज़ इति सामुद्रिकपोतमार्गः सामान्यतः अनावृतः भवतु। ईरान देशस्य परमाणुकार्यक्रमस्य च प्रवर्तमानगतिरोधः समाप्तः भवतु। अपरतः ईरान देशेनापि क्षेत्रीयदेशैः सह सततं कूटनीतिकसम्पर्कः प्रवर्तमानः अस्ति। अथ इस्रायेल् देशेनापि स्पष्टम् उक्तं यत् ईरान देशः स्वपरमाणुकार्यक्रमम् अग्रे वर्धयति चेत् असौ आवश्यकं कार्यान्वयनस्य आवश्यकस्य कारणात् पृष्ठे न सरिष्यति। एतस्मात् वैश्विकोर्जापणानि प्रभावितानि सन्ति। राष्ट्रमण्डल क्रीडानां ग्लास्गो इत्यत्र भव्यं समापनं सम्पन्नं। 30-उत्तर-2000 शताब्दिकसंस्करणस्य आयोजनाय अहमदाबादनगरेणापि आतिथ्यनेतृत्वदायित्वं गृहीतमस्ति। अथ सम्पन्नासु क्रीडासु भारतेन 13 स्वर्णपदकानि समेत्य 49 पदकानि विजितानि। एतेन समं भारतं क्रीडास्तरे 4थे स्थाने स्थितम्। मासेषु विशिष्टस्य श्रावणमासस्य अद्य प्रथमः सोमवासरः अस्ति। शिवालयेषु शिवलिङ्गेषु जलाभिषेकार्थं श्रद्धालूनां सम्मर्दः दृश्यमानः अस्ति। नागेन्द्रहाराय, त्रिलोचनाय, भस्माङ्गरागाय, महेश्वराय शिवाय नन्तुं तत्र नित्याय शुद्धाय दिगंबराय आगताः जनभक्ताः हर हर महादेव इत्युद्घोषैः भक्तिमयं वातावरणं गुञ्जायमानं कुर्वन्ति। मध्यप्रदेशे शुभावसरे एतस्मिन् उज्जैननगर्यां भगवतः महाकालेश्वरस्य प्रथमा श्रावणी शोभायात्रा प्रवर्तिता भवेत्। सायं 4 वादने शोभायात्रायाः प्राक् महाकालेश्वर मंदिरे विशिष्टा पूजा विधीयमाना स्यात्। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।